ॐ ततो रावणनीतायाः सीतायाः शत्रुकर्षणः इयेष पदमन्वेष्टुं चारणाचरिते पथि यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव स्मृतिर्मतिर्द्युतिदाक्ष्यं सकर्मसु न सीदति अनिर्वेदश्रियो मूलम् अनिर्वेदः परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्क मरुद्गणेभ्यः प्रियान्न सम्भवे दुःखम् अप्रियादधिकं भयं ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मनां रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः यद्यस्ति प्रतिशुश्रूषा यद्यस्ति चरितं तपः यदि वास्त्येकपत्नीत्वं सीतो भव हनूमतः निवृत्तवनवासां तं त्वयार्सार्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवम् इति श्री आञ्जनेय नवरत्नमाला स्तोत्रम् आञ्जनेय नवरत्नमाला स्तोत्रम्।